श्रीगुरुभ्यो नमः। अतः श्रीरामचन्द्राष्टकम्। सूर्यवंशभूपरत्नभद्रपीठसंस्थितं जानकीसमेतमब्जपत्रनेत्रशोभितं कैकेयीजलक्ष्मणाञ्जनेयमुख्यसंस्तुतं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। मन्दहाससुन्दरास्य पुण्डरीकमीश्वरं चण्डभानुगोत्रसिन्धुचन्द्रमिन्दिरावरं वन्द्यपादयुग्मदासचन्द्रमौळिसंस्मृतं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। गादिजातसप्ततन्तुविघ्नजातसंहरं चण्डिकेशचण्डचापदण्डखण्डनोत्करं भार्गवोग्रकोपशामकं सुवीरसंस्थितं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। सत्यसन्धतातदत्तवाक्यपालनोत्सुकं मित्रवर्यमित्रपुत्रशत्रुजीवनाशकं शौर्यधैर्यवीर्यवर्यसद्गुणौघमण्डितं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। वैरिपक्षभीतिहेतुचापबाणधारिणं रावणादिराक्षसेन्द्रजीवकालरूपिणं राज्यलाभपूर्णकामरावणानुजार्चितं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। श्रेष्ठरत्नवारचारुहारशोभिवक्षसं वारिवाहकान्तिदेहरम्यगौरवाससं सत्किरीटरत्नकङ्कणाङ्गदप्रभूषितं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। विश्वसृष्टिपालनान्तहेतुभूतचिन्मयं पाददासवाञ्छितार्थदानशौण्डमव्ययं रौप्यपीठभूतमध्वरूपवायुपूजितं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। साधुस्वर्णमण्डपस्थरत्नपीठराजितं पार्श्वभागसङ्गताञ्जनेयतार्क्ष्यसेवितं कादिशीमठीयभिक्षुवृन्दसम्प्रपूजितं रामचन्द्रमाश्रये अमरेन्द्रवृन्दवन्दितम्। काशीमठीयभुवनेन्द्रपदारविन्द वन्दारुचात्रवरदेन्द्रयतिप्रणीतम् रामाष्टकं पठति भक्तियुतो नरो यः प्राप्नोति मानसगतं सकलार्थजातम्। इति श्री वरदेन्द्रतीर्थकृतं श्रीरामचन्द्राष्टकं सम्पूर्णम्।